अथ 40 सर्गः। देवतानाम् वचः श्रुत्वा भगवान् वै पितामहः प्रत्युवाच सुसन्त्रस्तान् कृतान्तबलमोहितान् यस्येयम् वसुधा कृत्स्ना वासुदेवस्य धीमतः महिषी माधवस्यैषा स एव भगवान् प्रभुः कापिलम् रूपमास्थाय धारयत्यनिशम् धराम् तस्य कोपाग्निना दग्धा भविष्यन्ति नृपात्मजाः पृथिव्याश्चापि निर्भेदो दृष्ट एव सनातनः सगरस्य च पुत्राणाम् विनाशो दीर्घदर्शिनाम् पितामहवचः श्रुत्वा 33 देवाः परमसंहृष्टाः पुनर्जग्मुर्यथागतम् सगरस्य च पुत्राणाम् प्रादुरासीन्महास्वनः पृथिव्याम् भिद्यमानायाम् निर्घातसमनिस्वनः ततो भित्त्वा महीम् सर्वाम् कृत्वा चापि प्रदक्षिणम् सहिताः सागराः सर्वे पितरम् वाक्यमब्रुवन् परिक्रान्ता मही सर्वा सत्त्ववन्तश्च सूदिताः देवदानवरक्षांसि पिशाचोरगपन्नगाः न च पश्यामहेष्वन्ते अश्वहर्तारमेव च किम् करिष्याम भद्रन्ते बुद्धिरत्र विचार्यताम् तेषाम् तद्वचनम् श्रुत्वा पुत्राणाम् राजसत्तमः समन्युरब्रवीद्वाक्यम् सगरो रघुनन्दन भूयः खनत भद्रम् वो विभेद्य वसुधातलम् अश्वहर्तारमासाद्य कृतार्थाश्च निवर्तत पितुर्वचनमासाद्य सगरस्य महात्मनः 60 पुत्रसहस्राणि रसातलमभिद्रवन् खन्यमाने ततस्तस्मिन् ददृशः पर्वतोपमम् दिशागजम् विरूपाक्षम् धारयन्तम् महीतलम् सपर्वतवनाम् कृत्स्नाम् पृथिवीम् रघुनन्दन धारयामास शिरसा विरूपाक्षो महागजः यदा पर्वणि काकुत्स्थविश्रमार्थम् महागजः खेदाच्चालयते शीर्षम् भूमिकम्पस्तदा भवेत् ते तम् प्रदक्षिणम् कृत्वा दिशापालम् महागजम् मानयन्तो हि ते राम जग्मुर्भित्त्वा रसातलम् ततः पूर्वाम् दिशम् भित्त्वा दक्षिणाम् बिभिदुः पुनः दक्षिणस्यामपि दिशि ददृशुस्ते महागजम् महापद्मम् महात्मानम् सुमहत्पर्वतोपमम् शिरसा धारयन्तम् गाम् विस्मयम् जग्मुरुत्तमम् ते तम् प्रदक्षिणम् कृत्वा सगरस्य महात्मनः 60 पुत्रसहस्राणि पश्चिमाम् बिभिदुर्दिशम् पश्चिमायामपि दिशि महान्तमचलोपमम् दिशागजम् सौमनसम् ददृशुस्ते महाबलाः ते तम् प्रदक्षिणम् कृत्वा पृष्ट्वा चापि निरामयम् खनन्तः समुपाक्रान्ता दिशम् सोमवतीम् तदा उत्तरस्याम् रघुश्रेष्ठ ददृशुर्हिमपाण्डुरम् भद्रम् भद्रेण वपुषा धारयन्तम् महीमिमाम् समालभ्य ततः सर्वे कृत्वा चैनम् प्रदक्षिणम् 60 पुत्रसहस्राणि बिभिदुर्वसुधातलम् ततः प्रागुत्तराम् गत्वा सागराः प्रथिताम् दिशम् रोषादभ्यखनन् सर्वे पृथिवीम् सगरात्मजाः ते तु सर्वे महात्मानो भीमवेगा महाबलाः ददृशः कपिलम् तत्र वासुदेवम् सनातनम् हयम् च तस्य देवस्य चरन्तमविदूरतः प्रहर्षमतुलम् प्राप्ताः सर्वे ते रघुनन्दन ते तम् यज्ञहनम् ज्ञात्वा क्रोधपर्याकुलेक्षणाः खनित्रलाङ्गलधरा नानावृक्षशिलाधराः अभ्यधावन्त सङ्क्रुद्धास्तिष्ठतिष्ठेति चाब्रुवन् अस्माकम् त्वम् हि तुरगम् यज्ञयम् हृतवानसि दुर्मेधस्त्वम् हि सम्प्राप्तान् विद्धि नः सगरात्मजान् श्रुत्वा तद्वचनम् तेषाम् कपिलो रघुनन्दन रोषेण महताविष्टो हुङ्कारमकरोत्तदा ततस्तेनाप्रमेयेण कपिलेन महात्मना भस्मराशीकृताः सर्वे काकुत्स्थसगरात्मजाः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे 40 सर्गः।